ब्राह्मी माहेश्वरी चैव कौमारी वैष्णवी तथा वाराही चैव चेन्द्राणी चामुण्डा सप्तमातरः विभूतिर्भूतिरैश्वर्यम् अणिमादिकम् अष्टधा अणिमा महिमा चैव गरिमा लघिमा तथा प्राप्तिः प्राकाम्यम् ईशत्वं वशित्वं चाष्टभूतयः उमा कात्यायनी गौरी काली हैमवतीश्वरी शिवा भवानी रुद्राणी शर्वाणी सर्वमङ्गला अपर्णा पार्वती दुर्गा मृडानी चण्डकाम्बिका आर्या दाक्षायणी चैव गिरिजा मेनकात्मजा विनायको विघ्नराजा द्वैमातुरगणाधिपाः अप्येकदन्तहेरम्बा लम्बोदर गजाननाः कार्तिकेयो महासेनः शरजन्मा षडाननः पार्वतीनन्दनस्कन्दः सेनानिरग्निभूर्गुहः बाहुलेयस्तारकजित् विशाखशिखिवाहनः षाण्मातुरशक्तिधरः कुमारः क्रौञ्चदारणः भृङ्गिरिटस्तण्डु नन्दिनौ नन्दिकेश्वरे कर्णमूटी तु चामुण्डा चर्ममुण्डा तु चर्चिका इन्द्रो मरुत्वान् मघवा बिडौजाः पाकशासनः वृद्धश्रवा शुनासीरः पुरुहूतः पुरन्दरः जिष्णुर्ले कर्षभशक्रः शतमन्युर्दिवस्पतिः सुत्रामा गोत्रभिद्वज्री वासवो वृत्रः वृषा वास्तोष्पतिः सुरपतिः बलारातिश्शिचीपतिः जम्भभेदी हरिहयः स्वाराण्णमुजिसूदनः सङ्क्रन्दनो दुश्चवनः तुराषाण्मेघवाहनः आखण्डलसहस्राक्षः ऋभुक्षा तस्य तु प्रिया पुलोमजा शचीन्द्राणी नगरीत्वमरावती हय उच्चैश्रवासूतः मातलिर्नन्दनं वनम्।